नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। ओम नमो भगवते रामकृष्णाय। श्री रामकृष्ण भगवतः दिव्य लीला क्षेत्रस्य बेलुड मठस्य उपकंठे विराजमाने रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थाने रामकृष्ण मिशन विवेकानंद एजुकेशनल एंड रिसर्च इंस्टीट्यूट इत्यत्र संस्कृत दर्शन विभागे भवतां सर्वेषां हार्दं स्वागतम्। इदं शैक्षणिक शोध संस्थानं मानित विश्वविद्यालयत्वेन डीम्ड यूनिवर्सिटी रूपेण पंचोत्तर 2000तमे संवत्सरे प्रतिष्ठापितः। युगाचार्याणां श्रीमद् विवेकानंद स्वामी चरणानां पुण्य नाम धन्ये अस्मिन् मानित विश्वविद्यालये यतिवराणां विद्वद्वराणां च मार्गदर्शने अनवरतं ब्रह्मयज्ञः प्रवर्तते। अत्र सप्तोत्तर 2000तमे वर्षे स्थापितः संस्कृत विभागः अद्यावधि शास्त्राणां रक्षणे प्रसारणे संवर्धने च यतमानः विद्यते। स्वाध्याय प्रवचने एव तपः तद्धि तपस्तद्धि तपः इति तैत्तिरीय श्रुतिम् अनुसंदधानाः विभागीयाः अध्यापकाः अध्येतारश्च अहर्निशि अध्ययनाध्यापने शोधकार्ये च आत्मानं व्यापारयन्ति। शास्त्रेषु व्युत्पत्तिं कांक्षतां विद्यालाभाय यथावसरं विचारगोष्ठीः अभ्याससत्राणि शास्त्रव्याख्यानमालाः च आयोज्यन्ते अस्मिन् विभागे। अस्माकं प्रतिकुलाधिपतिस्वामिपादानाम् आदेशेन विगते वर्षे संस्कृत दर्शन विभागे अस्मिन् श्रवण मननानुकूला शास्त्राध्ययन रूपा अभ्यास सत्रमाला अंतरराष्ट्रीय स्तरे आरब्धा। तत्र प्रथम पर्याये मीमांसा शास्त्रस्य प्राथमिकं ग्रंथम् अर्थसंग्रहम् अध्यगीष्महि। द्वितीय पर्याये व्याकरण शतकोटिः आयोजिता या अधुना प्रतिसायं विद्युदन्तर्जाल माध्यमेन ऑनलाइन प्रचलन्ती अस्ति।
अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति पाणिनीयं सूत्रं तत्र अध्ययन विषयः। अयमत्र तृतीय पर्यायः। तृतीये अस्मिन् अभ्याससत्रे ईश्वर कृष्ण विरचिता सांख्यकारिका अध्ययन विषयः। अद्य जनवरी मासस्य तृतीयं दिनाङ्कम् आरभ्य अग्रिम मासस्य तृतीयं दिनाङ्कं यावत् रविवासरान् विहाय इदं सत्रं भविष्यति। त्रिविध दुःख प्रहाणं प्रतिपादयतः सांख्य दर्शनस्य इदम् अध्ययनं वैदिक शांति पाठेन उपक्रम्स्यते। कृष्ण यजुर्वेदीय पाठानुसारिणः शांति मंत्रान् पठिष्यन्ति। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य त्यागिनः ब्रह्मचारिणः। श्री गुरुभ्यो नमः। हरिः ओम। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। आनो दिवो बृहतः पर्वतादा सरस्वती यजतागन्तु यज्ञम्। वाग्देव्यै नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि। ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु। अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः। नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ शान्ति शान्ति शान्तिः। ॐ तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये। दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। ॐ यच्छन्दसा वृषभो विश्वरूपः
छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय ॐ शान्तिः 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 ॐ मधुवाताऋतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः ॐ शान्तिः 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 ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु। शांति मंत्रान् सस्वरं पठितवद्भ्यः संस्थानस्य ब्रह्मचारिभ्यः धन्यवादाः। अधुना भगवत् श्रीरामकृष्ण परमहंसदेवस्य स्तुतिरूपेण गीतेन प्रार्थनां विधत्ते श्री स्वामी शिवपूर्णानंद महाराजः। स्वामिनः अस्यैव विश्वविद्यालयस्य कृषिविज्ञानकेन्द्रस्य संयोजकाः, कृषिविज्ञाने कृतशोधकार्याश्च स्वागतवचनपूर्वकं स्वामिनः गानार्थम् आहूयन्ते। चण्डाल प्रतिहतरयो यस्य प्रेम प्रवाहः लोकातीतोऽप्यहह न जहौ लोककल्याणमार्गम्। त्रैलोक्येऽप्यप्रतिममहिमा जानकी प्राणबन्धो त्रैलोक्येऽप्यप्रतिममहिमा जानकी प्राणबन्धो भक्त्या ज्ञानं वृतवरवपुः सीतया यो हि रामः। स्तब्धीकृत्य प्रलयकलितं वाहवोत्थं महान्तं हित्वा रात्रिं
प्रकृति सहजाम् अन्धतामिश्रमिश्राम् गीतं शान्तं मधुरमपि यः सिंहनादं जगर्ज गीतं शान्तं मधुरमपि यः सिंहनादं जगर्ज सोऽयं जातः प्रथितपुरुषो रामकृष्णस्त्विदानीम् सोऽयं जातः प्रथितपुरुषो रामकृष्णस्त्विदानीम् नरदेव देव जय जय नरदेव नरदेव देव जय जय नरदेव नरदेव देव जय जय नरदेव शक्ति समुद्र समुत्थतरङ्गं दर्शित प्रेम विजृम्भितरङ्गं शक्ति समुद्र समुत्थतरङ्गं दर्शित प्रेम विजृम्भितरङ्गं संशय राक्षसनाशमहास्त्रम् संशय राक्षसनाशमहास्त्रं यामि गुरुं शरणं भव वैद्यं नरदेव देव जय जय नरदेव नरदेव देव जय जय नरदेव अद्वयतत्व समाहितचित्तं प्रोज्ज्वल भक्ति पटावृतवृत्तम् अद्वयतत्व समाहितचित्तं प्रोज्ज्वल भक्ति पटावृतवृत्तं कर्मकाले वरमद्भुतचेष्टम् कर्मकाले वरमद्भुतचेष्टम् यामि गुरुं शरणं भव वैद्यं नरदेव देव
मधुरस्वरेण गीतं गीतवते श्री स्वामी शिवपूर्णानंद महाराजाय सनमस्कारं धन्यवादाः। अत्र उपस्थिताः सन्ति उपनवतिः पञ्जीकृतवन्तः भागग्राहिणः। तेषु उपदशाः सन्यासी ब्रह्मचारिणः, ततोऽन्ये विद्यार्थिनः विद्यार्थिन्यः, शिक्षकाः, शोधकर्तारश्च। भवतां सर्वेषां प्रीतिपूर्वकं सशुभाशयम् अत्र सत्रे स्वागतं व्याहरामः। अद्यतन विद्यासत्रे अस्मन्मध्ये विराजन्ते अस्य मानित विश्वविद्यालयस्य प्रतिकुलाधिपतयः प्रो चान्सलर पूजनीयाः श्रीमदात्मप्रियानंद स्वामी पादाः, पूज्याः अस्य विश्वविद्यालयस्य आदितः 15 वर्षाणि यावत् कुलपतयः आसन्। 16 वर्षात् प्रतिकुलाधिपतयः भूत्वा विद्यायज्ञे बद्धदीक्षाः सन्ति। पूज्याः शास्त्राणां संरक्षणे संवर्धने संप्रसारणे च सर्वदा संस्कृताध्यापकान् संस्कृताध्येतॄन् च प्रेरयन्ति, प्रोत्साहयन्ति, प्रेम्णा पालयन्ति च। श्रीचरणानां सश्रद्धं हार्दं स्वागतं व्याहरामः। सर्वैः दार्शनिकैः अवश्याध्येयत्वात् सांख्यकारिकाध्ययन रूपं विद्यासत्रं भवतु इत्येतत् श्रीचरणानां मनीषा। तेषाम् एव आदेशेन इदं सत्रम् आयोजितम्। दर्शनमात्रे सांख्यगतानि तत्वानि भान्ति। यद्यपि सिद्धान्तेषु भेदः स्यात्, तथापि सांख्यप्रोक्तानि बहूनि तत्वानि सर्वसाधारणानि इत्यतः अस्य अध्ययनं सर्वेषां बोधप्रदम्। दुःखत्रयाभिघात चिन्तनात् उपक्रान्ते अस्मिन् सांख्यकारिका ग्रन्थे सत्कार्यवादादयः युक्तिपूर्वम् उपस्थापिताः। यथा असदकरणादुपादानग्रहणात् सर्वसंभवाभावात् शक्तस्य शक्यकरणात् कारणभावाच्च सत्कार्यम् इति स्थितिः सांख्यानाम्। अस्यां नवमकारिकायां पञ्चयुक्तयः प्रादर्शी ग्रन्थकृता। एवं आन्तं युक्तियुक्तं विषयं प्रतिपिपादयिषितम् अत्र। एवं भूतस्य दर्शनशास्त्राधारभूतस्य ग्रन्थस्य अध्ययनम् अत्र प्रवर्तते। अस्य अध्ययनसत्रस्य शुभारम्भं स्ववचोभिः कृत्वा आशीर्भिः अस्मान् अनुगृह्णन्तु इति श्रीचरणेषु सादरं निवेदयामः। ॐ यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै तम्हदेवम् आत्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये।
निष्कलं निष्क्रियं शान्तं निरवध्यं निरञ्जनम् अमृतस्य परं सेतुं दगधेऽन्धनमिवानलम् ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय आविराविर्मयेधि रुद्रयत्ते दक्षिणं मुखं तेन मां पाहि नित्यम् ॐ शान्ति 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 नमः श्री यतिराजाय विवेकानंद स्फुरये सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयो श्रित्वा प्रणमामि मुहुर्मुहुः। We have started a series of what we call close reading of the Shastras. Close reading means study of the Shastras, word for word, line by line, based upon the commentaries of the Acharyas. In Sanskrit, this has a specific name, Shravana Manana. Shravana is listening to the scriptures from the Acharya. Manana is reflection, contemplation on the meaning of what has been listened to. And Nididhyasana is getting absorbed in the meaning to such an extent that the entire Shastra percolates through your veins and becomes part of your being. श्रोतव्यो मंतव्यो निदिध्यासितव्यः आत्मा वा अरे द्रष्टव्यः. The Brihadaranyaka Upanishad, Yagyavalkya says, this Atman has to be realized, seen. How? Through Shravana, Manana, Nididhyasana. So we have chosen the Shad Darshana, the 6 Astika Darshana, theistic systems of Indian philosophy, of which Sankhya, Vedanta, and Yoga are considered extremely important, very relevant for the present day. Although Nyaya Vaisheshika and the Purva Mimamsa are also relevant. But these 3, particularly the Vedanta and Yoga, taken up and popularized by Swami Vivekananda, and Sankhya Darshana by Kapila Muni, forms the basis of both Yoga and Sankhya, Vedanta. And we are now about to celebrate the Makara Shankaranti. And the Kapila Muni's ashram is supposed to be at the Ganga Sagara. We do not know exactly where these people lived. Legend has it that he is in the Ganga Sagara. And one of the outstanding saints and philosophers of our country is a Kapila Muni. And the Bhagavan also says among the Munis and Kapila in the Vibhuti Yoga. And his contribution is so relevant and scientific in the present age. That is the beauty of Sankhya. Swami Vivekananda says the Sankhyan cosmology will be put in the surest foundations through the discoveries of modern science. He wanted an investigation, a research into Sankhyan cosmology. And the beauty of Sankhya is the twofold division of the entire existence as consciousness and unconsciousness. Chaitanya and Jada, Purusha and Prakriti. Investigation into Prakriti, unraveling the laws of nature and having faith in the laws of nature is called science. And investigating into the nature of consciousness, Purusha Chaitanya, and having faith in the laws that govern the world of consciousness, this is called a religion or philosophy. So religion and philosophy, as well as science, have come together in the modern age
as Swami Vivekananda prophesied long ago in his Jnana Yoga lectures. Religion and science shall come together and shake hands. Poetry and philosophy will become friends. This will be the religion of the future, and if we can work it out, that will be for all peoples and for all times. That was Swami Vivekananda's great vision of the union of science and religion, of consciousness and jada. In the modern age where science is so important thanks to technology, and consciousness has been relegated to the background, we are now seeing a revival of the studies in consciousness once again. In our university also, bearing Swami Vivekananda's hallowed name, we have started a center for consciousness studies. We study everything outside, but we do not study the person who is studying all this. The Triputi in Vedanta, which is well known, the known outside, which is Prakriti, and the knower, who is Chaitanya consciousness, the Purusha, and the process of knowing, which is called knowledge. Jnata, Gyeya, and Jnana. These are called the Triputi, and the whole attempt in Vedanta is transcend this Triputi. And knower cannot be known as an object. The famous statement of the Brihadaranyaka Upanishad, Vijñātāramare kena vijñāniyāt. How can you know the knower? The beauty of Sankhya is the analysis of the Prakriti and dissecting the Prakriti in terms of what the Sankhya calls as Triguna, Sattva, Rajas, and Tamas. This is one of the outstanding discoveries of Kapila Muni, the Triguna, which has been accepted by Vedanta in completeness and several other philosophies. This is the stroke of genius of Kapila. The entire world of existence, nature, is of the nature of Trigunas, and Purusha, the embodied being, the Jiva, is also controlled by the Triguna. The whole attempt in yoga, for example, is Purusha Prakriti Viveka. What you call yoga is not union with the ultimate, as we normally think it to be, but it's a process of meditation. Yoga Samadhi, the Vyasa Bhashya, the first sutra of Patanjali's Yoga Sutra, Yoga Chittavritti Nirodha. What is that meditation? What is the Samadhi? That is Purusha Prakriti Viveka, separating the Purusha from the Prakriti. Bhagavan Buddha, who propounded what we call the Nastika Darshana, not believing in the Vedas per se, also believed in the idea of separating the Prakriti, how you dissociate yourself from the Triguna, although he uses different terminology. All suffering comes by the association of the Prakriti with the Purusha. Purusha by himself is absolutely calm and tranquil and joyful. When he associates himself with the Prakriti, all trouble and sufferings begin. So the Yoga Sutra says, therefore, following the Sankhyan method, Tada drashta swarupe avasthanam. When you dissociate yourself to Prakriti, when there's a connection between the Prakriti and the Purusha ceases to exist, then the Purusha attains aloneness. This is not loneliness. Loneliness, there is sorrow. The aloneness which is beyond loneliness, which is called Kevalatva. Kaivalya Prapti. So the Sankhya Darshana, therefore, is a very important darshana, and a scientific study of the Shastra in the light of the modern discoveries of science was Swami Vivekananda's great vision. And
he said the 24 cosmic principle, Chadurvimshati Tattva, the Pancha Mahabhuta, Pancha Sukshma Bhuta, Tanmatras, Panchakarmendriyas and Pancha Jnanendriyas, Manas, Buddhi, Ahankara and Prakriti, form the basis of what we call the external universe. Universe which is both physical, sthula, gross, subtle, sukshma, and causal, karana. Beyond the sthula, sukshma, karana, beyond the 24 cosmic principles, is the Purusha, which is completely separate from all this. This idea has been taken up by most of the scriptures of Hinduism, the Sanatana Dharma. The Bhagavad Gita extensively talks about the Sankhyan idea of the Trigunas. Although, very interestingly, there seems to be no mention of the Triguna in any of the Upanishads, the major Upanishads, on which Bhagavan Bhashyakara Shankaracharya commented. So it appears, therefore, that this is an extremely different kind of thought which is post-Upanishadic. And the Bhagavad Gita, being the essence of the Upanishads, also taking a resort to all the ideas which came later, is an extraordinarily universal, comprehensive scripture of all of humanity, in which, beginning with the Purusha or the Atman, the highest Ajatavada, the doctrine of non-origin, in the second chapter of the Bhagavad Gita, moving on and ending with the Triguna and varieties of entities which we encounter in the modern age and the ancient age, interpreting them in terms of the Triguna. Sattvika, Rajasika and Tamasika. Karma, Karta, Jnana, Dhriti, Buddhi, name it. And the Bhagavan Sri Krishna has a wonderful analysis of all these entities, feelings, emotions, thoughts, as Sattvika, Rajasika and Tamasika, which form the basis of our life in this world. So the Upanishad talks about the transcendental reality, which may not be useful for living in this world. And the Sankhya gives the Sattvika, Rajasika and Tamasika paradigms with which you can live in this world. In the modern age, Sri Ramakrishna, Sarada Devi, his divine Shakti, and Swami Vivekananda, who interpreted, we believe they form the Shruti Prasthana, Smriti Prasthana, and Nyaya Prasthana, respectively, of the Vedanta tradition. They talked about the transcendental and the immanent, that which is beyond and that which is on the earth, that which is absolute, that which is relative, that which is infinite and which is finite, living always in the threshold of both, which Ramakrishna called the Bhava Mukha, in a state of Vijnana. So we are blessed to be sitting in the feet of Sri Ramakrishna and all his disciples and followers, along with the Shakti. Sashaktika Sri Ramakrishna Saparshada Upasana that we are doing through these seminars. He gave a complete understanding of this world. When you're in the world, you should follow the laws of Prakriti. When you're beyond, you follow the laws of consciousness. Don't mix these two up. So we often make this mistake and get confused. Sri Ramakrishna was the most practical. The first teaching of this Yugavatara to his first disciple, Sri Sarada Devi, was one, Chand Mama, Shokalari Mama. The uncle moon is everybody's uncle. That means you can directly approach God
without any intermediary. No medium is required. God is your very own. Vedantically interpreted, He is the soul of your soul, as Ramanuja would say, or He is your own self. The Atman, as Shankara would say, He is the nearest of the near and the dearest of the dear. He is the Priyatama, He is the essence of Priyatva. As Vrihadaranyaka would say, Navare sarvasya kamaya sarvam priyam bhavati atmanastu kamaya sarvam priyam bhavati. Wherever there is Priyatva, love, dearness, it is the presence of the Atman which makes it possible. So first teaching is about the existence of God, loving God, making Him His very, very own. He is yourself. The second teaching which He gave to Holy Mother, যেখানে যেমন সেখানে তেমন, যখন যেমন তখন তেমন, যাকে যেমন তাকে তেমন. According to time, place and circumstance, you should behave in the proper way. To each person according to his temperament, in each circumstance according to that circumstance, in each place according to that place, and each time according to the times. This is the realm of Prakriti. Balancing the Prakriti and Purusha, transcending all of them, at the same time living in Prakriti, knowing the Prakriti is a manifestation of the same absolute. This is a remarkable Vedantic, practical life philosophy which Sri Ramakrishna gave, and Swami Vivekananda translated this as a huge movement of practical Vedanta. And we are fortunate here to have a great scholar who is our own student. He studied in the Veda Vidyalaya long ago. Then he studied in the Tirupati Rashtriya Vidyapith, which is now a central university. Dr. Rakesh Das, he is now an assistant professor in the Department of Sanskrit and Philosophy in our university. He is not only a very good scholar, he is an excellent exponent. He speaks clearly, lucidly, and in flawless Sanskrit. And you will know, those of you who are attending this workshop, what an excellent teacher he is. So all of you will greatly benefit. This Sankhya philosophy is a very, very important philosophy. And to be able to know the nuances of this philosophy from a scholar teacher like Dr. Rakesh Das is a great blessing. I hope you'll enjoy it. So the department headed by Swami Japasiddhananda, who himself was a great scholar of grammar as well as Vedanta, being a monk, he is extremely interested in organizing seminars and workshops. And he wants to keep the department vibrant with academic activity. When the Corona and in its various incarnations, Corona is changing its form. Why the Corona is so terrible is because it's the combination of Mahishasura and Raktavija. Mahishasura constantly changed forms. Durga Devi was trying to kill him, then he became a Mahisha, then became an elephant, then became a lion, and then Khadgapani, a man with a sword and so on. So this little fellow called the Corona COVID-19 virus mutates. Mutation is continuous changing of forms, which is perhaps what the Mahishasura story in the Purana means. And the Raktavija, every drop of blood falling down on the ground creates another Raktavija. So there is multiplication. So the entire virus is about mutation and multiplication. So it's extremely difficult to handle when we are now facing this terrible Rakshasa, combination of Raktavija, Asura, Raktavija, and Mahishasura. We are now having a new normal, as they now call it, the online, virtual, Mayic exposition of the Shastras. Maya has a beautiful translation now. Maya is not
unreal as is normally translated wrongly by some of the Western scholars. It is neither real nor unreal, but both. Sangapya Sangha, Vivayatmikano, Sangapyananga, Vivayatmikano, etc. in the Viveka Chudamani, Mahadbhuta, Nirvachaniya Rupa. So Maya is that which is neither real nor unreal, but a mixture of both. So this can be translated virtual reality. Virtual reality is not fully real, totally as physical reality, nor is it completely unreal. I'm seeing all of you, and you are seeing me. You can hear me, you can interact with me. So it is reality in a sense, but not reality in another sense. So the virtual workshop which you are holding, we invite all of you heartily and get benefit through this. So, Swagatam, Suswagatam to all of you, and my hearty congratulations to all the organizers, and good wishes to Rakesh, who is the Acharya of this workshop. Thank you so much. Om Shanti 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 Harihi Om Tat Sat Shri Ramakrishna Arpanamastu. प्रसंगोचितम् उदीर्य अस्मान् अनुगृहीतवद्भ्यः श्रीमदात्मप्रियानंद स्वामी पादेभ्यः प्रणति पुरस्सरन् धन्यवादाः। अस्य विद्यासत्रस्य प्रमुखः ऋत्विक् व्याख्याता डॉक्टर राकेश दास महोदयः। डॉक्टर राकेश दासः अस्माकं विश्वविद्यालये अस्मिन्नेव संस्कृतदर्शन विभागे सहायकाध्यापकत्वेन सम्प्रति सेवानिरतः। अयं महोदयः तिरुपतिस्थे राष्ट्रीय संस्कृत विश्वविद्यालये शिक्षा विषये शोध कार्यम् अकार्षीत्। शिक्षा प्रातिशाख्याभ्याम् आरभ्य अद्य यावत् संस्कृत ध्वनि विज्ञानस्य विकासः वचोभिज्ञान यंत्र निर्माण संदर्भे तस्योपयोगश्च एकम् अध्ययनम् इति विषये अध्यापकस्य के.वी. रामकृष्णमाचार्युलु महाभागस्य अधीने शोधम् अकरोत्। 14-द्विसहस्रतमे अनेन शोध पदवी प्राप्ता। सर्वदा अयं महोदयः संस्कृत कार्येषु शास्त्राध्यापने च निरतः। यत्र क्वापि संस्कृत कार्यं भवति चेत् तत्र साक्षात् परोक्षेण वा महोदयस्य साक्ष्यम् अवश्यं भवेत्। विभागे छात्रान् व्याकरणं पाठयति इति तु सत्यं, किन्तु तेन साकम् अन्यानि शास्त्राणि च पाठयति। विशेषतः संगणक यंत्रोपयोगी संस्कृतं यद् अस्मिन् काले नेचुरल लैंग्वेज प्रोसेसिंग इत्यादि उच्यते, तदपि छात्रान् पाठयति। महोदयस्य अस्मिन् क्षेत्रे विशेषः वैशिष्ट्यं विद्यते, काचित् विशेषाभिरुचिः विद्यते। तस्य अधीने शोध प्रबंधौ संगणकीय संस्कृत विषये एव संजातौ। एवं छात्रान् अत्र विभागे पारंपरिक शास्त्रेषु आधुनिक विद्यासु च व्युत्पादयति। अयं
महोदयस्य शतशः शोधपत्राणि सन्ति, उपदशाः ग्रन्थाः विद्यन्ते, विविधेषु क्षेत्रेषु अस्य प्रवेशः। शास्त्रं व्याकरणं तु स्वकीयं, तदतिरिच्य कथारचना, पद्यनिबन्धः इत्यादिषु प्राप्तगतिः अयं प्रतिभावान् छात्राणाम् उत्साहं प्रददत् अत्र सेवायां निरतः। महोदयस्य अधीने षडधिकाः शोधप्रबन्धाः जाताः। एवं भूतः कुशलः शास्त्रेषु प्रतिभान्वितश्च विद्वान् अस्माकं विभागे सम्प्रति इमं विद्यायज्ञं निर्वर्तयति। श्वः प्रभृति महोदयस्य ग्रन्थव्याख्या भविता। विद्वांसं डॉक्टर राकेश दास महोदयं प्रीतिपूर्वकं स्वागतं व्याहरामि। अस्मिन् अभ्याससत्रस्य उद्घाटनसत्रे प्रधानं भाषणं विधातुम् उपस्थितः अस्ति काशीतः अन्तर्जालमाध्यमेन उपागतः डॉक्टर सच्चिदानंद मिश्र महोदयः। काशी हिंदू विश्वविद्यालये दर्शन धर्म विभागे अध्यापकत्वेन प्रोफेसर रूपेण सेवानिरतः अस्ति। अयं विद्वान् बहुषु शास्त्रेषु कृतपरिश्रमः, न्यायशास्त्रे विद्यावारिधिम् अपूरयत्। काश्यां राष्ट्रपति प्रशस्ति भाजः वसिष्ठ त्रिपाठी महोदयस्य सकाशे न्यायाभिमतस्य ईश्वरस्य दर्शनान्तरदृष्ट्या पर्यालोचनम् इति विषये 97-तमे वर्षे शोधकार्यम् अनेन कृतम्। महोदयस्य शतशः शोधपत्राणि विविधासु शोधपत्रिकासु प्रकाशिताः। तस्य लेखः छात्राणां मार्गदर्शकः। तादृशी व्युत्पत्तिः अस्य। दशशः प्रौढाः ग्रन्थाः अनेन व्यरचिषत। यथा व्युत्पत्तिवादग्रन्थे स्वकीया व्याख्या अकारि अनेन हिंदी भाषया, तथा न्यायदर्शन ग्रन्थस्य विस्तृतं प्रास्ताविकं हिंदी भाषया स्वोपज्ञ व्याख्या च व्यरचि। उभौ अपि इमौ ग्रन्थौ भारतीय विद्या प्रकाशनेन प्रकाशितौ उपलभ्येते। अयं पारंपरिकः विद्वान् डॉक्टर सच्चिदानंद मिश्र महाभागः भारतीय तत्वानुसंधान परिषदि इंडियन काउंसिल ऑफ फिलोसॉफिकल रिसर्च इत्यत्र सदस्य संपादकत्वेन मेंबर सेक्रेटरी रूपेण शास्त्र सेवा निरतः विद्यते। एवं भूतः विपश्चित् अस्मदामन्त्रणम् अंगीकृत्य अत्र समुपस्थितः इति अभिनन्दामः। पुनश्च महोदयाय स्वागतं व्याहृत्य सत्रस्यास्य प्रधानं भाषणं विदधातु इति निवेदयामः। स्वागतं महोदय। नमो नमः।
निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। परमश्रद्धेयाः स्वामी श्री आत्मप्रियानंद महोदयाः अस्य कार्यक्रमस्य निर्देशकत्वं वहन्तः आचार्याः जपसिद्धानंद महोदयाः अस्य कार्यक्रमस्य प्रधान व्याख्यातारः आचार्याः राकेश दास महोदयाः अत्र समुपस्थिताः विभिन्नेभ्यः विश्वविद्यालयेभ्यः अनेके प्रतिभागिनः छात्राः विद्वांसश्च अद्य अस्मिन् कार्यक्रमे अस्य अभ्याससत्रस्य प्रथमे सत्रे सांख्यकारिका विषयम् अवलम्ब्य वक्तुम् अहं समाहुतः। मम पूर्ववक्तृभिः सम्यगेव सांख्यकारिकायाः महत्त्वं प्रतिपादितम्। सांख्यदर्शनं प्राचीनतमं दर्शनं भवति भारतीय परंपरायां। यदि प्राचीनतमं न भवति चेत् तर्हि प्राचीनतमेषु दर्शनेषु अन्यतमं दर्शनम् इदम् अवश्यमेव भवति। यतोहि तथा कस्यचित् दर्शनस्य पौर्वापर्यं निर्धारयितुम् अस्माकं सामर्थ्यं नास्ति निश्चितरूपेण, परन्तु इदं दर्शनं प्राचीनतमेषु दर्शनेषु अन्यतमं भवति अत्र नास्ति कस्यचिदपि विदुषः विप्रतिपत्तिः। इदं तावत् श्रूयते यदा गौतमबुद्धः तत्र ज्ञानप्राप्त्यर्थं गतः तदा सांख्य दर्शनस्य द्वौ विद्वांसौ सः प्राप्तवान्। तयोः साकं वार्तां कृत्वा तदनन्तरं तु सः विचारितवान्। तत्र सांख्यदर्शनस्य तादृशं महत्त्वं विद्यते यत् सांख्यदर्शनं प्रायशः सर्वाण्यपि दर्शनानि स्वकीयया चिन्तनपद्धत्या विकासकरणे सामर्थ्यं प्रददाति। न केवलम् आस्तिकदर्शनान्येव सांख्यदर्शनात् प्रभावं स्वीकुर्वन्ति यथा वयं सर्वे जानीमः। प्रायशः तत्र एकत्र आचार्य स्वामिवर्यैः विवेकानंद महाभागैः एवं प्रोक्तमस्ति यत् सांख्यदर्शनम् एव प्रायशः परिनिष्ठितं सत् अद्वैत वेदांत रूपेण परिणतं भवति। तथैव सांख्यदर्शनस्य प्रभावः श्रीमतां रामानुजाचार्य महोदयानां दर्शनेपि परिलक्षितो भवति। यतोहि तत्रापि यथा चित् अचित् ईश्वर रूपेण यथा प्रतिपादनं विधीयते तत् सर्वमपि प्रतिपादनं सांख्य दर्शनम् आधारीकृत्यैव प्रवर्तते। यतोहि तत्र चितः यत् स्वरूपं तत्स्वरूपं प्रायशः सांख्य दर्शनानुसारिणः पुरुषस्यैव स्वरूपम्। अनन्तरं च अचितः यत् स्वरूपं तत्स्वरूपं सांख्य दर्शने स्वीकृतायाः प्रकृतेरेव स्वरूपं भवति। न केवलम् इदमेव अपितु अनन्तरम् अन्यान्यपि दर्शनानि सांख्य दर्शनतः प्रभावं स्वीकृत्यैव परिष्कृतानि भवन्ति। यथा तावत् स्वीकर्तुं शक्यते, द्रष्टुं शक्यते यथा कश्मीर शैव दर्शनं यद्भवति तद् दर्शनमपि प्रायशः द्वयोः ज्ञानक्रिययोः ऐक्यं स्वीकुर्वत्
परिष्कृतं भवति। ज्ञानक्रिये शिवेनैक्यात् एवं तत्र श्रूयते। तत्र एवं वस्तुतः अवगन्तव्यं यत् सांख्यदर्शने मुख्यतया द्वैतदृष्टिः परिप्रतिपादिता विद्यते। ज्ञानक्रिययोर्द्वैतम्। यस् ज्ञानं भवति तत् क्रिया न भवितुमर्हति। या क्रिया सा ज्ञानं नैव भवितुमर्हति। तर्हि ज्ञानक्रिययोः अत्यन्तं पार्थक्यं स्वीकर्तव्यम् इति विद्यते कश्चन विश्वासः सांख्यदर्शनस्य। तं विश्वासमेव स्वीकृत्य सांख्यदर्शनस्य पदार्थव्यवस्था तत्त्वमीमांसा निर्धारिता भवति। यतोहि तत्र एकं तत्त्वं भवति यत् परिणामी तत्त्वं भवति, अपरं तत्त्वं भवति यत् परिणामी तत्त्वं न भवति, सर्वथा कूटस्थ तत्त्वं भवति। पुरुषस्तु सर्वथा कूटस्थ तत्त्वं भवति। तत्र किमपि परिवर्तनं न जायते। प्रकृतिः भवति, तत्र परिवर्तनं जायते। प्रकृतिस्तावत् नितरां परिवर्तिता भवति। अतएव प्रकृतेः पुरुषात् अत्यन्तं भेदः। द्वयोः ऐक्यं न भवितुमर्हति इति सांख्यदार्शनिकानां सिद्धान्तः। इममेव सिद्धान्तं स्वीकृत्य परिणामवादम् आधारीकृत्य तत्त्वानां व्यवस्था तत्र प्रतिपाद्यते। अतएव तत्र एवं प्रोच्यते व्यक्ता व्यक्तज्ञ विज्ञानात्। किमपि तावद् व्यक्तं भवति, किंचित् अव्यक्तम् अस्ति, किमपि च न व्यक्तं न वा व्यक्तं केवलं ज्ञरूपम्। तर्हि यद् ज्ञरूपं भवति, ज्ञस्वरूपं भवति, तद्भवति पुरुषः। पुरुषस्य कदाचिदपि परिणामो न भवति। कूटस्थ नित्यता तस्य। प्रकृतेस्तु परिणामी नित्यता भवति। तर्हि एवं स्वीकर्तुं शक्यते तत्र द्विधा नित्यतायाः व्यवस्था। परिणामी नित्यतायाः व्यवस्था, सा परिणामी नित्यता प्रकृतौ विद्यते। यदा प्रकृतेः परिणामो भवति तदानीं सपरिणामः वस्तुतः प्रकृतेः परिणामः भवति, प्रकृतिरूप एव सः परिणामः। प्रकृति विकृत्योः वस्तुतः किमपि अंतरं नास्ति। येयं प्रकृतिः सा प्रकृतिः अव्यक्तावस्थापन्ना विकृतिरेव। येयं विकृतिः सा व्यक्तावस्थापन्ना प्रकृतिरेव। कार्यकारणयोः नितराम् अभेदः भवति। अतएव कार्यकारणयोः कः संबंधः, कीदृशः संबंधः विद्यते। यदि अभेदः, तर्हि यत् कार्यं कार्यात् भवति, यथा यत् कार्यं जलानयनादिकं घटात् कर्तुं शक्यते तत्सर्वमपि कार्यं मृत्तिकातः अपि भवेत् इति आपत्तिरापतिता भवति। तत्तु न स्वीकर्तुं शक्यते अनुभव विरोधात्। अतएव सांख्यदर्शनस्य या प्रवृत्तिः, या अभिरुचिः, या दिशा, सा दिशा कार्यकारणयोरभेदं प्रतिपादयन्ती प्रचलति। परन्तु कार्यकारणयोरभेदं प्रतिपादयन्ती सा वस्तुतः सर्वमपि विचित्रं करोति। अतएव सांख्यदर्शनस्य परिणतिः भवति अद्वैत वेदान्ते कदाचित्। कदाचित् तस्यैव सांख्यदर्शनस्य परिणतिः बौद्धदर्शनरूपेणापि भवति। यतोहि तत्र प्रकृति पुरुषयोः अत्यन्तं भेदः स्वीक्रियते। पुनश्च धर्म धर्मिणोः एकता स्वीकृता भवति।
तत्र तु विपरीत पद्धत्या धर्माणामेव सत्ता यथा वैभाषिकैः स्वीक्रियते धर्मिणः सत्ता नैव स्वीकृता। अतएव सांख्यदर्शनस्य प्रतिपक्षिदर्शन रूपेण बौद्धदर्शनं परिष्कृतं भवति। पुनश्च सांख्यदर्शनस्यैव परिष्कृतं स्वरूपं कदाचित् अद्वैत वेदांत रूपेण परिनिष्ठितं भवति, कदाचित् तदेव रामानुजाचार्यस्य विशिष्टाद्वैत वेदांत रूपेण परिणतं भवति, कदाचित् तदेव कश्मीर शैव दर्शन रूपेणापि परिणतं भवति। यतो हि यदि ज्ञानक्रिययोः अभेदः नैव स्वीकर्तुं शक्यते तर्हि द्वयोः सत्ता कथं समाना भवितुमर्हति। द्वयोः सत्तां समानां ब्रवीति सांख्यदर्शन। तर्हि यतो हि प्रकृतिः यः भवति सापि परिणामी नित्या, पुरुषः यः भवति सः कूटस्थ नित्यः। द्वयोरपि तुल्यता विद्यते, कस्यचिदपि मिथ्यात्वं नास्ति, द्वयोरपि पारमार्थिकत्वं विद्यते। पारमार्थिकत्वं द्वयोरपि परिणामे नित्यता नित्यायाः प्रकृतेरपि कूटस्थ नित्यस्य पुरुषस्यापि। परन्तु अद्वैत वेदांतेन किमाचरितम्? अद्वैत वेदांतेन तावत् परिणामी नित्यायाः प्रकृतिस्वरूपायाः मायायाः मिथ्यात्वं प्रतिपादितम्, न पारमार्थिकत्वं। मिथ्यात्वं वस्तुतः असद्रूपता तथा न भवति। यथा इदानीमेव आचार्यचरणैः श्रद्धेयैः स्वामी आत्मप्रियानंद महोदयैः प्रतिपादितं विवेक चूड़ामणिम् उद्धरता सन्नाप्युभयात्मिकानो अनया रीत्या। तर्हि इयं प्रकृतिः पारमार्थिकी नास्ति, अर्थात् द्वयोः स्तरसाम्यं नास्ति, प्रकृतिपुरुषयोः स्तरसाम्यं नास्ति। अतएव प्रकृतिः सती माया मिथ्या, पुरुषस्तु न मिथ्या, पुरुषस्तु पारमार्थिकः इति रीत्या अद्वैत वेदान्तिनः स्वकीयं सिद्धान्तं प्रतिपादयन्ति। परन्तु विशिष्टाद्वैत मतानुसारिणस्तावत् ईश्वरस्यापि प्रकृतेः पुनश्च चितः सर्वस्यापि पारमार्थिकत्वं समानमेव स्वीकुर्वन्ति। तथा समानमेव पारमार्थिकत्वं स्वीकुर्वन्तः एते विशिष्टाद्वैत मतानुयायिनः परमार्थ मिथ्या व्यवस्थां न स्वीकुर्वन्ति। अतएव पश्यतु, यदि कश्चन सांख्य दर्शनानुसारं चलति चेत् तर्हि द्वैत दृष्टिरायाति। परन्तु सा द्वैत दृष्टिः यदा परिष्कृता भवति, परिमार्जिता भवति, तर्हि तस्याः द्वैत दृष्टेः पर्यवसानम् अद्वैते कदाचित्, कदाचित् विशिष्टाद्वैते, कदाचित् तु तस्यैव अवस्थानं भवति कश्मीर शैव दर्शने। यतो हि तत्र ज्ञानक्रिययोरैक्यं स्वीक्रियते। सांख्य दर्शने यह सिद्धान्तः स्वीकृतः आसीत् यत् ज्ञानक्रिययोरैक्यं न भवितुमर्हति, स सिद्धान्तस्तु परित्यक्तः इदानीम्। एवं तावत् प्रतिपाद्यते यत् ज्ञानक्रिययोरपि ऐक्यं भवितुमर्हति। यदि ज्ञानक्रिययोरैक्यं भवितुमर्हति चेत् तर्हि किञ्चित् अद्वैत दर्शनं तादृक् भवितुमर्हति। यादृग् अद्वय दर्शनं कश्मीर शिवाद्वयवादी दर्शनं भवति। अतएव सांख्य दर्शनस्य मूलं यदस्ति तद् अत्यन्तं प्राचीनम्। सांख्य दर्शनस्य विषये
तत्र श्वेताश्वतरोपनिषदि प्रतिपाद्यते अजामेकां लोहित कृष्ण शुक्लां। तर्हि तत्र अजामेकां लोहित कृष्ण शुक्लां एवं वदता एवं तावत् प्रतिपादितं भवति यत् इदं सांख्यदर्शनं प्राचीनमस्ति, उपनिषत् स्वपि प्रतिपादितं। पुनश्च आचार्य शंकरः यदा भाष्यं लिखति तत्र भाष्ये प्रधान मल्ल निबर्हण न्यायेन सांख्य दर्शनस्यैव खण्डनम् इदं प्रथमतया सविदधाति। कथं तावत् सांख्यस्य प्रधानमल्लता भवति? एवं प्रतीयते यत् आचार्य शंकरस्य आविर्भाव काले इदं सांख्य दर्शनं तथा परिष्कृतमासीत्, तथा परिपुष्टमासीत्, तथा स्वीकृतमासीत्, येन इदम् आयाति यत् उपनिषदाम् एष एवाभिप्रायः। अतएव ईक्षत्यधिकरणे ईक्षतेर्ना शब्दम् इति वदता आज बादरायणेन तं सूत्रं यदा व्याख्यातुं प्रवर्तते आचार्य शंकरः, तदा आचार्य शंकरः ततः आरभ्य एवं प्रतिपादयति यत् कथम उपनिषदां तात्पर्यं सांख्यदर्शने न भवेत्। तर्हि उपनिषदां तात्पर्यं सांख्यदर्शने विद्यते इति विद्यते काचित् अभिमतिः, इति विद्यते कश्चन सिद्धान्तः। अतएव सांख्यदर्शनं तथा न प्रतिपादयति, सांख्यदर्शनं तथा औपनिषदं न भवति। अत्र तु तं तौपनिषदं पुरुषं पृच्छामः, औपनिषदं पुरुषं पृच्छामः यदा एवं प्रोच्यते तर्हि उपनिषदां किं तात्पर्यमस्ति, किम् उपनिषदां तात्पर्यं तथा विद्यते यथा सांख्यदार्शनिकाः प्रतिपादयन्ति न वा प्रतिपादयन्ति। तत्र विद्यते विप्रतिपत्तिः। अतएव तां विप्रतिपत्तिं दूरीकर्तुं समाधातुं भगवान् भाष्यकारः शंकराचार्यः प्रतिपादयति यत् वस्तुतः अयं तावत् प्रधानमल्लः, परन्तु श्रुतीनां तात्पर्यं तत्र नास्ति। अतएव सांख्यदर्शनस्य निराशः भगवता शंकरेण क्रियते, परन्तु सांख्यदर्शनमेव शरणरूपेण प्रतीयते रामानुजाचार्याय। अतएव रामानुजाचार्यः सांख्यदर्शनम् आधारीकृत्यैव विशिष्टाद्वैतवाद सिद्धान्तं प्रतिपादयति। तत्र एकस्तु सांख्यदर्शनस्य सिद्धान्तः गुणविषयकः सिद्धान्तः, यतोहि तत्र त्रयः गुणाः भवन्ति। इमे तावत् त्रयः गुणाः नैयायिकानां रीत्या गुणाः न भवन्ति। इमे तावत् गुणाः भवन्ति बन्धकत्वात्, बन्धजननात्। गुणो नाम रज्जुः, रज्ज्वा बन्धनं भवति, रज्ज्वा बन्धनं भवति, तथैव गुणेभ्यः बन्धनं भवति। अतएव यस्तावत् मुक्तिमिच्छति तेन तावत् निस्त्रैगुण्य मार्गः स्वीकर्तव्यः। अतएव प्रोच्यते निस्त्रैगुण्ये पथि विचरतः को विधिः को निषेधः। यदि कश्चन निस्त्रैगुण्ये पथि विचरति तर्हि तत्र कश्चन विधि निषेधः कौचित् विधि निषेधौ नस्तः।
तत्र किं कारणं? यतो हि यदि कश्चन रागवान् अस्ति, यदि कश्चित् द्वेषवान् अस्ति, यदि कश्चन कञ्चित् द्वेष्टि, यदि कश्चन रागयुक्तः, तर्हि तदर्थं विधिरपेक्षितः, निषेधोऽपि अपेक्षितः। परन्तु नास्ति विधिः, नास्ति निषेधः। यतो हि यः निस्त्रैगुण्ये पथि विचरति तस्य रागद्वेषौ न स्तः। रागद्वेषयोरभावे काचिदपि आवश्यकता नास्ति विधिनिषेधयोः। सः रागद्वेष विमुक्तात्मा विषयान् इन्द्रियैश्चरन्, यथा गीतायां प्रोच्यते। रागद्वेष विमुक्तात्मा विषयान् इन्द्रियैश्चरन्, यस्तावत् रागद्वेष विमुक्तात्मा भवति स तावत् स्थितप्रज्ञः भवति, तस्य प्रज्ञा स्थिता भवति। अतएव स्थितिप्रज्ञतया सः सर्वथा सन्मार्गे एव प्रचलति। अतएव सर्वत्रापि सात्विक राजसिक तामसिक रूपेण प्रवृत्तीनां प्रतिपादनं क्रियते। अस्मिन् विषये तु सर्वाण्यपि दर्शनानि सांख्य दर्शनस्य अधमरणानि भवन्ति। यतो हि सर्वत्रापि दर्शनेषु सांख्य दर्शन प्रदर्शितया रीत्या एव सात्विक राजसिक तामसिक विभागः। पुराणेष्वपि गीतायाम् अन्यत्रापि सर्वत्र एषः विभागस्तावत् सांख्य दर्शनानुसार्येव भवति। अतएव यः कश्चन भारतीय दर्शने प्रवेशम् इच्छति तदर्थं सांख्य दर्शने प्रवेशः अत्यन्तम् आवश्यकः। अतएव इदं तावत् अत्यन्तं सौभाग्यकरम्, अत्यन्तं प्रमोदस्थानं यद् भवतां संस्था इदम् अभ्याससत्रं स्वीकरोति। तत्र अभ्याससत्रे सांख्यकारिकायाः अनुपदपाठनं भविष्यति। तेन तावत् छात्राः, विद्यार्थिनः, शोधार्थिनश्च सांख्यदर्शनस्य सम्यक् परिचयम् अधिगमिष्यन्ति इति विद्यते मम विश्वासः। यतो हि सांख्यदर्शनस्य अयं ग्रन्थः, यद्यपि अयं ग्रन्थः अत्यन्तं स्वल्पः ग्रन्थः, लघुकायः ग्रन्थः, परन्तु लघुकायेपि अस्मिन् ग्रन्थे सांख्यदर्शनस्य सिद्धान्ताः तथा प्रतिपादिताः सन्ति, सूक्ष्मरूपेण प्रतिपादिताः सन्ति, येन सांख्यदर्शनस्य परिचयः भवति। सांख्यदर्शने परिचयं प्राप्तः नरः अन्यान्यपि दर्शनानि सम्यक्तया अधिगन्तुं पारयति। यदि सांख्यदर्शने प्रवृत्तिः नास्ति, प्रवेशः नास्ति चेत् तर्हि सः जनः कदाचिदपि अद्वैतवेदान्तं नैव अधिगन्तुं पारयति, नैव कथञ्चिदपि विशिष्टाद्वैतवेदान्तं, न वा कथञ्चिदपि कश्मीरशैव दर्शनं, पुनश्च अन्यान्यपि वेदान्तप्रस्थानानि न अधिगन्तुं पारयति यदि सांख्यदर्शने प्रवेशः नास्ति चेत्। योगदर्शनं तु सांख्यदर्शनस्य समानतन्त्रमेव विद्यते। अतएव अनेकत्र सांख्ययोग रूपेण दर्शनस्य संप्रदायस्य अस्य नाम श्रूयते। गीतायामपि आचार्य भगवता कृष्णेन एवं प्रतिपादितमस्ति, सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पंडिताः। सांख्ययोगौ पृथक् स्तः इति केवलं बालाः एव वदन्ति, न पंडिताः। पंडितास्तु द्वयोः ऐक्यं जानन्ति। यद्यपि तत्र श्लोके सांख्ययोगयोः
यत् परिगणनम् अस्ति तत् वस्तुतः सम्यक्तया सांख्ययोग दर्शनयोः तत्र परिगणनं नास्ति, परन्तु तत् परिगणनं सांख्ययोग दर्शनयोरपि भवितुमर्हति, अत्र नास्ति काचित् संशीतिः। यतोहि सांख्यदर्शनस्य सर्वेपि सिद्धान्ताः प्रायशः योगदर्शनेपि स्वीकृताः भवन्ति। योगदर्शनेपि यत् प्रतिपादितमस्ति तत् सर्वमपि सांख्यदर्शन प्रतिपादितया रीत्या एव समर्थितम्, अन्यथा तु योगदर्शनं समर्थितमेव न भवति। अतः एव सांख्ययोगदर्शनयोः द्वयोरपि तथा सम्बन्धः विद्यते यथा न्यायवैशेषिकयोः सम्बन्धः। अतः एव इदं दर्शनं प्राथमिक दर्शन रूपेण अवश्यमेव अवगन्तव्यं भवति। भारतीय परंपरायां यान्यपि दर्शनानि सन्ति तानि सर्वाण्यपि दर्शनानि सांख्य दर्शने अधिगते सत्येव सम्यक्तया अवगतानि भवन्ति। यद्यपि तत्र एवं वक्तुं शक्यते यत् न्यायदर्शनं वैशेषिकदर्शनं वा सांख्यदर्शन परिचयं विनापि ज्ञातुं शक्यते, परन्तु तत्रापि अवगमस्य यद् दार्ढ्यं भवति, अवगमस्य या गभीरता भवति, सा गभीरता तद्दार्ढ्यं सांख्यदर्शनाधिगमेनैव आयाति, अन्यथा नैव समायाति। अतः एव सर्वेषामपि कृते सांख्यदर्शने प्रवेशः, सांख्यदर्शनस्य परिचयः सम्यक्तया अपेक्षितः भवति। अतः एव ये तावत् अस्य कार्यक्रमस्य, अस्य सत्रस्य आयोजनं कुर्वन्ति ते धन्यवाद भाजिनो भवन्ति इति विद्यते मम विश्वासः। अधिकं न ब्रवीमि, कार्यान्तरेषु तत्र अपेक्षा विद्यते मम, अतः एव अत्रैव एतदेव उक्त्वा अहं विरमामि। बहवः धन्यवादाः, नमस्काराः। धन्यवादः प्रोफेसर सच्चिदानंद मिश्र महोदयाय सांख्यकारिकाभ्यास सत्रस्य उद्घाटन सत्रे प्रासंगिकम् उक्त्वा समग्रस्य सांख्यदर्शनस्य प्रारूपम् उपस्थापितवते महोदयाय सादरं कृतज्ञताः। धन्यवादः महोदय। सम्प्रति वयं निवेदयामः अस्माकं विभागस्य प्रियः अध्यापकः डॉक्टर राकेश दास महोदयः अस्मिन् प्रसंगे किंचित् वदतु इति। यद्यपि महोदयस्य ग्रंथव्याख्या श्वः आरभ्य भविता, तथापि सांख्यदर्शनस्य विषये अस्मिन् प्रसंगे अद्य अत्र किंचित् वदतु इति निवेदयामः। महोदय। सा मे वाग्देवता निवदतु वदने सर्वदा सुप्रसन्ना। योऽन्तःप्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अजामेकां लोहितशुक्लकृष्णां बह्वी प्रजा सृजमानां नमामः। अजायेतां जुषमाणां भजन्ते जहत्येनां भुक्तभोगान् नुमस्तान्। कपिलाय नमस्तस्मै येनो अविद्यो दधौ जगति मग्ने कारुण्यात् सांख्यमयी नौरिव विहिता प्रतरणाय। सनकश्च सनन्दश्च तृतीयश्च सनातनः कपिलश्चासुरिश्चैव वोढुः पञ्चशिखस्तथा सप्तैते ब्रह्मण पुत्राः सप्त प्रोक्ता महर्षयः।
कपिलाय महामुनये मुनये तस्य शिष्याय चासुरये पंचशिखाय तथेश्वर कृष्णाय ते नमस्यामः। ओम नमः कपिलादिभ्यः सांख्य संप्रदाय कर्तृभ्य ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। अत्र समुपस्थितेभ्यः अस्य विश्वविद्यालयस्य कुलपतिचरेभ्यः सम्प्रति प्रतिकुलाधिपतिभ्यः स्वामिभ्यः आत्मप्रियानंद महाराजेभ्यः अस्माकं अस्य विभागस्य विभागाध्यक्षेभ्यः पूज्यचरणेभ्यः जपसिद्धानंद स्वामिभ्यः इतः पूर्वं सांख्यदर्शनस्य परिचयम् उपस्थापितवद्भ्यः अस्य सत्रस्य मुख्यवक्तृभ्यः आचार्येभ्यः श्रीमद्भ्यः सच्चिदानंद मिश्र महाभागेभ्यः प्रणतिततिः वितीर्य अत्र श्रोत्ररूपेण समागतेभ्यः अपि यथास्थानं श्रद्धाभिनन्दनानि विज्ञाप्य अद्यतनस्य विषयस्य प्रस्तावं करोमि। अस्माकं श्वः आरभ्य ग्रन्थपाठः भविष्यति। अस्माकं अग्रिमस्य मासात्मकस्य अस्य अभ्याससत्रस्य पाठप्रक्रिया एवं वर्तते। प्रथमतः सांख्यदर्शनस्य सामान्य परिचयः, तत ऊर्ध्वं महर्षेः कपिलस्य परिचयः, सांख्यस्य आचार्य परंपरा, ईश्वर कृष्णः तथा च सांख्यकारिका तयोः परिचयः, सांख्यदर्शनस्य इतरे प्रकरणग्रन्थाः के सन्ति तद्विषये सामान्यम् आलोचनम्, ततः ऊर्ध्वं मंगलाचरणं, सांख्यज्ञानस्य प्रयोजनं, मंगलाचरणादारभ्य एव सांख्यकारिका ग्रन्थस्य आलोचनं प्रारभ्यते। मंगलाचरणं सांख्यज्ञानस्य प्रयोजनं, ततः परं प्रमाणमीमांसा, सत्कार्यवादः, त्रैगुण्यविमर्शः, प्रकृतिः, पुरुषः, प्रकृतिपुरुषसंयोगः, सृष्टिक्रमः, ततः परं व्यक्ततत्त्वानां स्वरूपं, व्यक्ततत्त्वानि यथा बुद्धिः, अहंकारः, इन्द्रियाणि, तन्मात्राणि, अनन्तरम् इन्द्रियग्राह्यविषयाः, करणानां, तत्र करणशब्दस्य प्रयोगः आधिक्येन भवति, करणानां विषयाः, तन्मात्रेभ्यः स्थूलविषयाणां विकासस्य प्रक्रिया, सूक्ष्मादिशरीराणां परिचयः, धर्म ज्ञान विवेक ऐश्वर्याणां फलम्, ततः 50 तत्वानां विपर्यय अशक्ति तुष्टि सिद्धीनाम् अवान्तर भेदेन 50 तत्वानां परिचयः, एवञ्च अन्ते व्यक्ताव्यक्तज्ञ विज्ञानं कथं संभवति इति विषये चर्चां कृत्वा सामान्यतः अस्य ग्रन्थस्य पाठः समाप्स्यते। अस्माकं सांख्यकारिका एव पाठ्यः विषयः वर्तते। तस्मात् वस्तुतः एवम् अभिप्रयन्ति विद्वांसः, तत्र सांख्यकारिकायाः सांख्यतत्त्वकौमुदी ग्रन्थस्यापि प्रतिपदपाठः अपेक्षितः अस्ति, किन्तु सः अग्रिमस्तरः भवति। आदौ सांख्यकारिकायाः सामान्यं परिचयं प्राप्य ततः अग्रे तत्त्वकौमुद्याः
व्याख्यानं सम्यक् भवति, अपि च अल्पेन कालेन तस्य सम्पूर्ण प्रतिपदपाठः अपि अशक्यो भवति इति कारणेन अत्र कारिकाणाम् आलोचनावसरे अस्माभिः तत्त्वकौमुदीस्थाः विषयाः अन्यासु टीकासु अपि तत्र तत्र ये विषयाः सरलतया अवगन्तुं शक्याः वर्तन्ते तादृशविषयाणामपि प्रस्तावः अत्र भविष्यति। अवश्यमेव प्रतिदिनम् आलोचितस्य अंशस्य अथवा पूर्वेषु दिनेषु आलोचितेषु अंशेषु जिज्ञासाः भवन्ति चेत् तस्य यथाशक्ति समाधानार्थमपि प्रयासः विधास्यते। तस्मात् निस्संकोचम् अत्र प्रश्नान् अपि भवन्तः उपस्थापयितुम् अर्हन्ति। तत्र न विद्यते कश्चित् संशयः। यथाशक्ति वयं तस्य उत्तराणि उपस्थापयितुं प्रयतिष्यामहे। इदानीम् अद्य बहुकालात् कार्यक्रमः प्रचलति। भवद्भिरपि बहुधा विविधविषयाः श्रुताः। अथापि सामान्यः अवशिष्टः कालः वर्तते। तत्र किञ्चिदिव सांख्यदर्शनस्य सामान्यं परिचयम् उपस्थापयामि। सांख्यदर्शनं तत्र संपूर्वकात् ख्याधातोः अस्य सांख्य शब्दस्य निरुक्तिः भवति। एवमस्ति संख्यायते यत्र तत् सांख्यं। किमत्र संख्यायते इत्युक्ते तत्त्वानां संख्यानम्। अतः एवं वदामः, पंचविंशतेः तत्त्वानां परिसंख्यानम् अस्मिन् दर्शने क्रियते। तस्मात् इदं सांख्यमिति उच्यते। अस्य दर्शनस्य मुख्य सिद्धान्तः भवति अत्यंत पुरुषार्थः। अत्यंत पुरुषार्थः इत्युक्ते मोक्षः। त्रिविध दुःखानाम् अत्यंत निवृत्तिरेव अत्यंत पुरुषार्थः। अत्यंत पुरुषार्थः कथं संभवति, तस्य कः उपायः इति चेत् सत्व पुरुषान्यताख्यातिः। सत्वम् इत्युक्ते व्यक्त अव्यक्त पदार्थाः। व्यक्त पदार्थाः बुद्धिम् आरभ्य पंचमहाभूतानि यावत् तद्विषये विस्तरेण चर्चा तु अग्रे भविष्यति। पुरुषः आत्मा। व्यक्ताव्यक्त पदार्थेभ्यः पुरुषस्य अन्यता ख्यातिः। अन्यस्य भावः अन्यता इत्युक्ते भेदः। एवञ्च सामान्यतः प्रकृति पुरुष विवेकः इति वक्तुं शक्यते। प्रकृति पुरुष विवेकः इत्युक्ते भेदज्ञानं। प्रकृतेः पुरुषस्य च परस्परं भेदज्ञानम् एव त्रिविध दुःखात्यन्त निवृत्तेरुपायः। अस्य सांख्यदर्शनस्य उपदेशः अपि सत्व पुरुषान्यताख्याति प्राप्तये भगवता कपिलेन कृतः वर्तते। यथा पूर्वं बहुभिः अत्र आलोचितम्,
सांख्य दर्शनम अत्यंतं प्राचीनं दर्शनं वर्तते। तत् प्रवक्तुः भगवतः कपिलस्य उल्लेखं वयम् उपनिषत्सु प्राप्नुमः, रामायणे महाभारते विविधेषु पुराणेषु च प्राप्नुमः। एवञ्च केवलं तत् प्रवक्तुः ऋषेः उल्लेखमात्रं न, अपि च तस्य शास्त्रस्य विस्तृतं वर्णनमपि, कपिलस्य उपदेशाः अपि तत्र तत्र महाभारते, श्रीमद्भागवते, अन्येषु पुराणेषु वितताः दृश्यन्ते। तत्र महाभारते एवं श्रूयते, प्रकृतेश्च गुणानाञ्च पंचविंशतिकं बुधा, सांख्ययोगे च कुशला बुध्यन्ते परमैषिणः। प्रकृतेः गुणानां च पंचविंशति तत्वानि अत्र विचार्यन्ते। तत् पूर्वमपि अस्माभिः आरम्भे एव उक्तं, तानि पंचविंशति तत्वानि कानि? प्रकृतिः, पुरुषः, एकादश इन्द्रियाणि, पंच तन्मात्राणि, पंच महाभूताः, एवं रूपेण पंचविंशति तत्वानाम् अत्र विचारः क्रियते। मया त्रयोविंशतिरुक्ता, तत्र मध्ये बुद्धिः अहंकारः इति तत्त्वद्वयम् एवम् आहत्य पंचविंशति तत्वानि अत्र विचार्यन्ते। महाभारते एवमपि श्रूयते, सांख्यदर्शनमेतावत् परिसंख्यानुदर्शनम्। आरम्भे एव अस्माभिः उक्तं, यत्र तत्त्वानां परिसंख्या क्रियते, परिगणनं क्रियते। एवं एवं तत्त्वानि सन्ति इति गणयित्वा दर्शयति आचार्यः। सांख्या प्रकुर्वते चैव प्रकृतिं च प्रचक्षते। सांख्यद परिसंख्यानुदर्शनं प्रकुर्वते प्रकृतिं च प्रचक्षते। यत्र परिसंख्या क्रियते अपि च प्रकृतेः उपदेशः भवति, एवञ्च तत्त्वानि चतुर्विंशति एव सन्ति इति परिसंख्यानं भवति। यद्यपि अस्माभिः आहत्य पूर्वं पंचविंशतिः इति उक्तं, तथापि वस्तुतः चतुर्विंशति अपि च पुरुषः एवं आहत्य पंचविंशतिः इति कृत्वा आदौ चतुर्विंशति प्राकृततत्त्वानि, ततः पुरुषः एवं आहत्य पंचविंशतिः एवं महाभारते अस्य दर्शनस्य विषय विमर्शः अपि दृश्यते। इदानीम् अस्य एव श्लोकस्य शान्तिपर्वणि भीष्मस्य युधिष्ठिरं प्रति उपदेशे इदम् आगच्छति। तस्य श्लोकस्य नीलकंठ व्याख्याने एवं वर्तते। परिसंख्या इत्यस्य कः अर्थः? परिसंख्या नाम स्थूल सूक्ष्म क्रमेण चिदात्मनि प्रपंच विलापनम, ताम परिसंख्याम अनुदर्शनम साक्षात्कारं संपादयन्ति इत्यर्थः। एवं अस्य व्याख्याने वर्तते। परिसंख्यानुदर्शनम् इत्युक्तं, तत्र परिसंख्या नाम का? परिसंख्या नाम स्थूल सूक्ष्म क्रमेण चिदात्मनि प्रपंच विलापनम। तत्र स्थूलभूतानां तन्मात्रेषु तन्मात्र सहितानां इन्द्रियाणाम् अहंकार तत्वे अहंकारस्य बुद्धौ बुद्धेः प्रकृतौ विलयः एवं रूपेण स्थूलस्य सूक्ष्मे एवं रूपेण विलापनं भवति। अग्रे तादृश्याः परिसंख्यायाः यद् साक्षात्कारं तत् सांख्याः कुर्वन्ति इति सांख्या प्रकुर्वते इत्यस्य सः अर्थः। परिसंख्यानुदर्शनं सांख्याः प्रकुर्वते। एवं चतुर्विंशतिस्तत्त्वानि तत्र स्पष्टतया प्रतिपादितानि इति कृत्वा इदं सांख्यम् इति उच्यते इति महाभारतकाराणां
तद् व्याख्याकाराणां च तात्पर्यम्। श्रीमद्भागवते कपिलस्य विषये उच्यते। कपिलस्तत्त्वसङ्ख्याता। तत्त्वसङ्ख्याता नाम तत्त्वानां संख्यानकर्ता इति सुबोधिनी व्याख्यायां व्याख्यायते। तत्त्वानां संख्यानकर्ता नाम तत्त्वानि परिगणयति। इदानीं तत्त्वानां परिगणने कः विशेषः? अतः अग्रे व्याख्याकारः वदति तत्त्वानां संदिग्धत्वात्। वस्तुतः अस्मिन् प्रपञ्चे कानि तत्त्वानि सन्ति, मौलिकतत्त्वानि कानि सन्ति, येषां परिगणनेन सर्वस्य प्रपञ्चस्य व्याख्यानं शक्यमस्ति। यथा उपनिषत्सु वर्तते, यथैकेन मृत्पिण्डेन ज्ञातेन सर्वं मृण्मयं विज्ञातं भवति। तद्वत् केषां तत्त्वानां ज्ञानेन अस्य प्रपञ्चस्य ज्ञानं संभवितुं शक्नोति। तेषां तत्त्वानां कः कश्चन वदति एतावन्ति तत्त्वानि, अन्यः वदति तावन्ति तत्त्वानि, एवं रूपेण सन्देहः वर्तते। तादृशस्य सन्देहस्य निरसनपूर्वकम् एतावन्ति एव तत्त्वानि सन्ति इति ऐदं प्राथम्येन परिसंख्यानम् उपस्थापितवान् भगवान् कपिलः इति कृत्वा इदं सांख्यं तत्त्वानां संख्यानं यत्र वर्तते तत् सांख्यम्। एवम् अस्य सांख्य दर्शनस्य प्रवक्ता भवति महर्षिः कपिलः। महर्षेः कपिलस्य विस्तरशः परिचयः अस्माभिः उपस्थापनीयः वर्तते। अद्य यावान् कालः अवशिष्टः तावता तत् न संभवति इति कृत्वा अद्य अत्र विरमामि। श्वः इतः एव पाठस्य प्रवृत्तिर्भविष्यति। सम्प्रति यदि कस्यचित् कोऽपि प्रश्नः विद्यते तर्हि पृच्छन्तु। महोदय, श्रूयते? उच्यताम्। महोदयेन उक्तं यत् वेदे साङ्ख्यदर्शनस्य वेदे साङ्ख्यदर्शनं प्रथितमस्ति। तर्हि वेदेभ्यः प्राक् अपि साङ्ख्यदर्शनमासीत्। तस्य एवं व्याख्यानं क्रियते। सांख्यं दर्शने प्रतिपादितं यद् ज्ञानं तद् ज्ञानं तु नित्यं ज्ञानम् इत्युक्ते अस्माकं या सृष्टिः भवति सा सृष्टिः तस्याः सृष्टेः प्रवाह नित्यता वर्तते। प्रवाह नित्यता नाम इदानीम् एकस्यां सृष्टौ वयं स्मः एकस्मिन् कल्पे। अयं कल्पः समाप्तः भवति, प्रलयः भवति। सर्वे जीवाः क्वचित् दर्शनमते अन्धतामिश्रे पतिताः भवन्ति, क्वचित् दर्शनमते ब्रह्मणि एव विलीनाः कियत्कालं स्थित्वा पुनः नवीना सृष्टिः यदा आरभ्यते पुनः स्वस्वकर्मानुसारं शरीरं गृहीत्वा कर्मफलम् उपभुञ्जते इति क्रमः। एवं यदा एव सृष्टिः आरभते तदा एव एतादृशस्य नित्यस्य ज्ञानस्य वेदरूपेण प्रकटनं भवति।
इदं सांख्यज्ञानमपि तादृशमेव प्रतिकल्पम् एवं रूपेण एव अस्य सांख्यज्ञानस्य उपदेशः जनानाम् उपकाराय भगवती श्रुतिः करोति। कपिलस्य माध्यमेन भगवतः कपिलस्य माध्यमेन तस्य उपदेशः लोके भवति। तस्मात् तथा उच्यते। अतएव तैः इदमपि उक्तं सर्वेषामपि दर्शनानां ज्ञानाय कपिलप्रोक्तस्य सांख्यस्य अपेक्षा वर्तते। यतः अस्य एव कपिलप्रोक्तस्य उपदेशस्य परिनिष्ठितं रूपं तावद् विविधवेदान्तेषु द्रष्टुं शक्यते। अन्ततो गत्वा प्रकृतिपुरुषविवेकः नाम नित्यानित्यवस्तुविवेकः इति वा उच्यताम्। तत् सर्वेषु अपि वेदान्तेषु सर्वेषु अपि सिद्धान्तेषु स्वीकृतः एव वर्तते। तस्य प्रथमोपदेष्टा तावत् कपिलः एव भवति। तं च नित्यानित्यवस्तुविवेकम् अन्तरेण आत्यन्तिककल्याणं न शक्यते इति श्रुतेरपि उपदेशः। तस्मादुच्यते इदं दर्शनम् अथवा एतद् दर्शने प्रतिपादितः विषयः श्रुतौ अपि उपदिष्टः अस्ति इति तात्पर्यतः इत्थमुच्यते। ततः प्रष्टारः न सन्ति इति भाति। समापयामः महोदय। एवम् अद्य समापयामः। श्वः। धन्यवादः डॉक्टर राकेशदास महोदयाय प्रसंगोचितं संग्रहेण उक्तवते। विशेषतः भगवतः कपिलमुनेः यः प्रणामः यत् संस्मरणं विहितं महोदयेन अत्यन्तम् उचितम् आसीत्। अस्माभिः अवश्यम् अस्मिन् प्रसंगे करणीयं महोदयेन विहितं। तत्रापि वेदांत पाठावसरेषु नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंश ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः इत्यादि रूपेण गुरुपरंपरा प्रणामः विधीयते। तं शिष्टं संप्रदायम् अनुगम्य महोदयेन सांख्याचार्याणां या प्रणतिः कृता तदर्थं विशेषतः पुनः महोदयाय धन्यवादं समर्पयामः। आनुषंगिकम् अत्र किंचित् वक्तव्यम्। प्रियाः भागग्राहिणः भवन्तः सर्वेपि प्रत्यहम् उपस्थिताः भवन्तु। उपस्थितिः यथासमयं भवति चेत् वरम्। यथासमयम् इत्यस्य अयमाशयः निर्दिष्टसमयात् अन्ततः 5 निमेषान् पूर्वतः एव अत्र अन्तर्जालमाध्यमेन प्रवेशः। इदं स्मर्तव्यम्। नियतोपस्थितिः यथा अपेक्ष्यते तथा समयेन आगमनम् अपि इष्टम् अपेक्षितम्। अन्यच्च परिप्रश्नानां विषये वक्तव्यम्। यदा व्याख्या प्रचलति मध्ये व्याख्यानमपि क्वचित् प्रष्टुं शक्यं, किन्तु वक्तुः यथा प्रवाहः व्याख्या प्रवाहच्छेदः यथा न स्यात् तथा आचरणीयम्। एवं कर्तुं शक्यमिति भाति। अत्र सल्लापकक्षः कश्चन विद्यते, चैट बॉक्स इति अस्ति। तत्र लिखित्वा वा स्थापयन्तु अथवा व्याख्यानान्ते साक्षात् वा पृच्छन्तु।
यदि संलापकक्षे लिखित्वा स्थाप्यते महोदयः तद् अवश्यं पश्यति। तत्क्षणे समाधेयश्चेत् प्रश्नः स्वयं महोदयः तस्य उत्तरं दास्यति। यदि तथा न स्यात् यथोचितं करिष्यति। अयं द्वितीयः विचारः। पुनश्च अत्र यः कार्यक्रमः अन्तर्जालमाध्यमेन प्रचलति तस्य चित्रध्वनिग्रहणविषये वक्तव्यम्। ऑडियो विजुअल रेकॉर्डिंग, वीडियो रेकॉर्डिंग, चित्रध्वनिग्रहणं क्रियमाणम् अस्माभिः। इदं सर्वमपि अस्माकं विभागस्य यूट्यूब वाहिन्यां चैनल मध्ये केभ्यश्चन दिनेभ्यः परम् अधिरोप्यते। तदा सर्वेषां सुलभं स्यात्। एतद् अनेन कारणेन अत्र अस्माभिः उच्यते प्रतिसप्ताहं वयं कांश्चन अभ्यासान् प्रश्नान् वा दद्मः। अभ्याससत्रं तदा एव सार्थकं स्यात्। एवं प्रश्नदानस्य अयमाशयः श्रुताः विषयाः अधीत्य लेखनेन बुद्धौ दृढाः भवन्ति। ये तावत् भागग्राहिणः सर्वेषु दिवसेषु उपस्थिताः अपि च प्रदत्तकार्याणि पूरयन्ति ते एव अन्ते प्रमाणपत्रभाजः भवितुमर्हन्ति। अतः सर्वेपि सश्रद्धं शृण्वन्तु, प्रश्नान् कुर्वन्तु, सक्रिय भागग्रहणं भवतु सर्वेषाम् इति आशास्महे। अनेन उद्घाटनसत्रमिदं समाप्तिं गच्छति। वयं शान्तिपाठेन समापयामः। ओम शांति शांति शांतिः। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु। जय राम कृष्ण। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।